अथ श्रीमदप्पय्य दीक्षितविरचितं महामहिमान्वितम् आदित्यस्तोत्रम् विस्तारायाममानं दशभिरुपगतो योजनानां सहस्रैः चक्रे पञ्चारनाभित्रितयवतिलसन् नेमिषट्के निविष्टः सप्तच्छन्दस्तु रङ्गौ हितवहनधुरो हायनां क्षत्रिवर्ग व्यक्तात्वत्थालिलङ्गा स्फुरत् मम पुरस्यन्दनश्चन्दबाणोः आदित्यैरप्सरोर्भिरुर्मुनिभिरवरैर्ग्रामणीहातु दानैः गन्धर्वैर्बालकिल्यै परिवृतदश मांसस्य कृत्स्नं रथस्य मत्यं व्याप्यादितिष्ठन् मणिरिव नभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्त श्रुतिनिकरघनि भावरूपः समिन्दे निर्गच्छन्दोर्कबिम्बान्निखिलजनिभृताम् आर्तनाडिप्रविष्टाः नाड्यो वस्वादिवृन्दार् अकगणमधुनस्तस्य नानादिगुत्ताः वर्षन्तस्तोयमुष्णं तुहिनमपि जलान्यापि बन्धः समन्तात् पित्रादीनां स्वदौषध्यमृतरसकृतो भान्ति कान्तिप्ररोहाः श्रेष्ठास्तेषां सहस्रेत्तिदिवनसुधयोः पञ्चदिग्व्याप्तिभाजां शुभ्रांशुं तारकौघं शशितनयमुखान् पञ्चचोद्भासयन्तः आरोगो व्राजमुख्यास्त्रिभुवनदहने सप्तसूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादाक्षिपन्तु आदित्यानाश्रिताः षण्णवतिगुण सहस्रान्वितारश्मियोन्ये मासे मासे विभक्तास्त्रिभुवन भवनं पावयन्तः स्फुरन्ति येषां भुव्यप्रचारे जगदवनकृतं सप्तरश्मुत्थितानां संसर्पे चादिमासे व्रतय जनमुखाः सत्क्रिया न क्रियन्ते आदित्यं मण्डलान्तस्फुरदरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजन दृग्यजुस्सामसेव्यं प्राप्यं च प्रापकं च प्रदितमतिपति ज्ञानिनामुत्तरस्मिन् साक्षात् ब्रह्मात्युपास्यं सकलभयहराभ्युद्गमं संश्रयामि यच्चक्त्याधिष्ठितानां तपनहिमजलोत्सर्जनादिर्जगत्याम् आदित्यानामशेषप्रभवति नियतस्वस्वमासाधिकारः यत्प्राधान्याव्यनक्ति स्वयमपि भगवन् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिम् स्वस्त्रीगन्धर्वयक्षाः मुनिवरभुजगाः यातु दानाश्च नित्यं नृत्यैर्गीतैरभीषु ग्रहणुदिवहनैः अग्रतः सेवया च यस्य प्रीतिं वितन्वन् इतपरिकरा द्वादशैते पृथ्व्याभिर्बालकिल्याः सरणिभणितिभिस्तं भजे लोकबन्धुम् ब्रह्माण्डे यस्य जन्मोदितमुषसि पर ब्रह्ममुख्यात्मजस्य ध्येयं रूपं शिरोदोश्चरणपदजुषा व्यावृतीनां त्रयेण तत्सत्यं ब्रह्म पश्यां यहरमहमभिदं नित्यमादित्यरूपं भूतानां भूनभस्वस्प्रभृतिषु वसतं प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं बुक्सामोद्गानगेष्णं निरतिशयनलसलोककामेशभावं सर्वावद्योदितत्वादुद्दिशतमुदितं ब्रह्मशम्भुं प्रपद्ये ओमित्युगीतभक्तेः अवयवपदिवमीं प्राप्तवक्त्यक्षरेऽस्मिन् यस्योपास्ति समस्तं दुरितम् अपनयत् वर्कबिम्बे स्थितस्य यत्पूजैकप्रादानान् यघमखिलमपि घ्नन्ति कृत्स्रुव्रतानि यातः सर्वोपतापान् हरतु परशिव
सोऽयमाद्यो विषग्नः आदित्यो मण्डलार्चित्पुरुषविभिदयात् यन्तमद्यागमात्मन् यागोपालाङ्गनाभ्यः नयनपदजुषा ज्योतिषा दीप्यमानं गायत्रीमन्त्रसेव्यं निखिलजनधियां प्रेरकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशम् उमावल्लभं संश्रयामि अप्राकल्पाशिताङ्गस्थिरपनितिमयं मण्डलं रश्मिभिभेदाः साहस्रास्तेषु सप्त श्रुतिभिरभिहिताः किञ्चिदूनास्तलक्षाः एकैकेषां चतस्रद्धनुद्दिनमणिर् आदिदेवस्य तिस्रः क्लप्ता तत्तत्प्रभावप्रकटन महिताः स्रक्तरा द्वादशैताः दुःस्वप्नं दुर्निमित्तं दुरितमखिलम् आप्यामायानप्यथाद्यान् दोषान् दुस्तान संस्तग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्दूनोति स्थिरां च श्रियमिह लभते मुक्तिमप्येति चाग्रे सङ्कीर्त्य स्तोत्ररत्नं सकृदपि मनुजप्रत्यहं पत्युरह्नाम् इति श्रीमत्तप्पय्यदीक्षितविरचित श्रीमद् आदित्यस्तोत्ररत्नं सम्पूर्णम्।